मानसिकस्य सर्वमङ्गलप्राप्तवाप्यात्तसत्यत्तम् आह्वानायिं च शुक्रवारे श्रीसुक्तार्चनं देवविषयमागं हरिः ओम् हिरण्यवर्णामलिनीं सुन्नतदां सुन्दरां रण्महीं लक्ष्मीं जातवेदोमापः कामजातवेदो लक्ष्मीं मणगामीं विश्यामरण्यं विन्देयं कामस्वम्भूतं पुरुषाणम् अश्वपूर्वां गतमस्यामस्तिनाथप्रमोदिनीं श्रियं देवे भक्मे श्रीमादेवी सुधा कांसोऽस्मिन् हिरण्यप्राहारां मात्रां ज्वलन्तीं तुप्तां तर्पयन्ते भक्मे स्थितां श्रियं चन्द्रां प्रभासां सदां गणन्तीं तां पद्मनीं शरणं प्रपद्ये लक्ष्मीं नश्यतां त्वां ने आदित्यग्निदक्षोदुर्वा दशभ्रान्तशान्तमायान्तराख्या भाग्या अलक्ष्मीः वैदमां दशकीर्तिन्मन्ना सह प्रातुं ददातु मे शुद्धविवाहामलां ज्येष्ठां लक्ष्मीं भूतं सर्वं दुर्गात् अन्तर्वाहां दुरादशामित्तुष्टाङ्गरीक्षरी ईश्वरीगं सर्वभूतानां त्वां योगत्वये श्रियं मनः कामागुमासः सत्यमहिमहि वचनां रूपण्यस्य श्वेतां यशः कर्तव्येन प्रजा बुधामयी सम्भगत्तमा श्रियं मासे मे कुले मात्रं पद्मानि महाभाष्टे स्मे क्षेदेवी नागरक्षमास्मे कुले आत्रामस्मिं निग्रां पद्मानं चन्द्रामरन्महीं लक्ष्मीं जातवेदोऽपः आत्रामस्कर्णीं मिष्टिं स्वर्णामि मालिं शुभ्यामरन्महीं लक्ष्मीं जातवेदोमापः कामजातवेदो लक्ष्मीं मनगानीं यस्यामरण्यं प्रभुं कामोदाशस्वानन्देयं दुर्गाणां पद्मप्रिये पद्मनि पद्मस्ते पद्मालये पद्मायदाक्षे विश्वप्रिये विष्णुमनोनुकूले पद्पादमयी सन्निधत्ताः श्रियै जातस्य श्रियाणिव्यास ददातु श्रियं वसानाम् अमृतं भजन्ति श्रियवदश्यं ददाति सन्दत्तं वृषावकृतं सन्दत्तं सन्ध्ये यहेवं वेदाः ओम महादेवे च विद्महे विष्णुपत्नी च धीमहि नो लक्ष्मीं प्रचोदयात् सैवचकुंभु ओम महादेवे च विद्महे विष्णुपत्नी च धीमहि नो लक्ष्मीं प्रचोदयात् कावेरी उदे च प्राहर्वात्मे आत्मनकायज्ञाय मंगलायै नमः अழைத்து வாழ்விப்பவள் கடாட்சமில்லோருக்கும்